अथ नवमः सर्गः। एतत् श्रुत्वा रहस्यूतो राजानमिदमब्रवीत् ऋत्विग्भिरुपदिष्टोऽयम् पुरा वृत्तो मया श्रुतः। सनत्कुमारो भगवान् पूर्वं कथितवान् कथां ऋषीणां सन्निधौ राजन् तव पुत्रागमं प्रति। कश्यपस्य तु पुत्रोऽस्ति विभाण्डक इति श्रुतः ऋष्यशृङ्ग इति ख्यातः तस्य पुत्रो भविष्यति। सवने नित्यसंवृद्धो मुनिर्वनचरः सदा पित्रनुवर्तनात्। द्वैविध्यं ब्रह्मचर्यस्य भविष्यति महात्मनः लोकेषु प्रथितं राजन् प्रैश्च कथितं सदा। तस्यैवं वर्तमानस्य कालसमभिवर्तता अग्रिं शुश्रूषमाणस्य पितरं च यशस्विनम्। एतस्मिन्नेव काले तु रोमपादः प्रतापवान् अङ्गेषु प्रथितो राजा भविष्यति महाबलः। तस्य व्यतिक्रमाद्राज्ञो भविष्यति सुदारुणा अनावृष्टिः सुघोरा वै सर्वभूतभयावह। अनावृष्ट्यां तु वृत्तायां राजा दुःखसमन्वितः ब्राह्मणान् श्रुतवृद्धांश्च समानीय प्रवक्ष्यति। भवन्तः श्रुतधर्माणो लोकचारित्रवेदिनः
शृङ्गं सुसत्कृतम् प्रयच्छ कन्यां शान्तां वै विधिना सुसमाहितः तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपत्स्यते केनोपायेन वै शक्यः इहानेतुं स वीर्यवान् ततो राजा विनिश्चित्य सह मन्त्रिभिरात्मवान् पुरोहितममात्यांश्च ततः प्रेष्यति सत्कृतान् श्रुत्वा व्यथिता विनतानाः न गच्छेम ऋषेर्भीता अनुनेष्यन्ति तं नृपम् वक्ष्यन्ति चिन्तयित्वा ते तस्योपायांश्च तत्क्षमान् आनेष्यामो वयं विप्रं न च दोषो भविष्यति एवमङ्गाधिपेनैव गणिकाभिर्ऋषेस्सुतः आनीतो वर्षयद्देवः शान्ता चास्मै प्रदीयते ऋष्य शृङ्गस्तु जामाता पुत्रांस्तव विधास्यति सनत्कुमार कथितम् एतावद्व्याहृतं मया अथ हृष्टो दशरथः सुमन्त्रं प्रत्यभाषत यथर्ष्य शृङ्गस्त्वानीतो विस्तरेण त्वयोच्यताम्